अथ अष्टादशोऽध्यायः। मोक्षसंन्यासयोगः। मोक्षसंन्यासयोगः। अर्जुन उवाच। अर्जुन उवाच। संन्यासस्य महाबाहो। संन्यासस्य महाबाहो। तत्त्वमिच्छामि वेदितुम्। तत्त्वमिच्छामि वेदितुम्। त्यागस्य च हृषीकेश। त्यागस्य च हृषीकेश। पृथक् केशि निषूदना। पृथक् केशि निषूदना। संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम्। संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम्। त्यागस्य च हृषीकेश पृथक् केशि निषूदना। त्यागस्य च हृषीकेश पृथक् केशि निषूदना। संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम्। त्यागस्य च हृषीकेश पृथक् केशि निषूदना। संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम्। त्यागस्य च हृषीकेश पृथक् केशि निषूदना। श्रीभगवानुवाच। श्रीभगवानुवाच। काम्यानां कर्मणां न्यासम्। काम्यानां कर्मणां न्यासम्। संन्यासं कवयो विदुः। संन्यासं कवयो विदुः। सर्वकर्मफलत्यागम्। सर्वकर्मफलत्यागम्। प्राहुस्त्यागं विचक्षणाः। प्राहुस्त्यागं विचक्षणाः। काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः। काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः। सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः। सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः। सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके। त्याज्यं दोषवदित्येके। कर्म प्राहुर्मनीषिणः। कर्म प्राहुर्मनीषिणः। यज्ञदानतपः कर्म। यज्ञदानतपः कर्म। न त्याज्यमिति चापरे। न त्याज्यमिति चापरे। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः। यज्ञदानतपः कर्म न त्याज्यमिति चापरे। यज्ञदानतपः कर्म न त्याज्यमिति चापरे। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः। यज्ञदानतपः कर्म न त्याज्यमिति चापरे। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः। यज्ञदानतपः कर्म न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र। निश्चयं शृणु मे तत्र। त्यागे भरतसत्तमा। त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र। त्यागो हि पुरुषव्याघ्र। त्रिविधः सम्प्रकीर्तितः। त्रिविधः सम्प्रकीर्तितः। निश्चयं निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। यज्ञदानः तपः कर्म। यज्ञदानतपः कर्म। न त्याज्यं कार्यमेव तत्। न त्याज्यं कार्यमेव तत्। यज्ञो दानं तपश्चैव। यज्ञो दानं तपश्चैव। पावनानि मनीषिणाम्। पावनानि मनीषिणाम्। यज्ञदानः तपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत्। रिपीट्। यज्ञदानः तपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञो दानं तपश्चैव पावनानि मनीषिणाम्। यज्ञो दानं तपश्चैव पावनानि मनीषिणाम्। यज्ञदानः तपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञो दानं तपश्चैव पावनानि मनीषिणाम्। यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञो दानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि। एतान्यपि तु कर्माणि। सङ्गं त्यक्त्वा फलानि च। सङ्गं त्यक्त्वा फलानि च। कर्तव्यानीति मे पार्थ। कर्तव्यानीति मे पार्थ। निश्चितं मतमुत्तमम्। निश्चितं मतमुत्तमम्। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च। कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च। कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च। कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। नियतत्यतु सन्न्यासः। नियतत्यतु सन्न्यासः। कर्मणो नोपपद्यते। कर्मणो नोपपद्यते। मोहात् तस्य परित्यागः। मोहात् तस्य परित्यागः। तामसः परिकीर्तितः। तामसः परिकीर्तितः। नियतत्यतु सन्न्यासः कर्मणो नोपपद्यते। नियतत्यतु सन्न्यासः कर्मणो नोपपद्यते। मोहात् तस्य परित्यागस्तामसः परिकीर्तितः। मोहात् तस्य परित्यागस्तामसः परिकीर्तितः। नियतत्यतु सन्न्यासः कर्मणो नोपपद्यते। मोहात् तस्य परित्यागस्तामसः परिकीर्तितः। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते। मोहात् तस्य परित्यागस्तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म। दुःखमित्येव यत्कर्म। कायक्लेशभयात् त्यजेत्। कायक्लेशभयात् त्यजेत्। स कृत्वा राजसं त्यागम्। स कृत्वा राजसं त्यागम्। नैव त्यागफलं लभेत्। नैव त्यागफलं लभेत्। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत्। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत्। स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत्। स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत्। स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म। कार्यमित्येव यत्कर्म। नियतं क्रियतेऽर्जुन। नियतं क्रियतेऽर्जुन। सङ्गं त्यक्त्वा फलं चैव। सङ्गं त्यक्त्वा फलं चैव। सत्यागः सात्विको मतः। सत्यागः सात्विको मतः। कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन। कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन। सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः। सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः। कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन। सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः। कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन। सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः। न द्वेष्ट्य कुशलं कर्म। न द्वेष्ट्य कुशलं कर्म। कुशलेनानुषज्यते। कुशलेनानुषज्यते। त्यागी सत्त्वसमाविष्टो। त्यागी सत्त्वसमाविष्टो। मेधावी छिन्न संशयः। मेधावी छिन्न संशयः। न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते। न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते। त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते। त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते। त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न हि देहभृता शक्यम्। न हि देहभृता शक्यम्। त्यक्तुं कर्माण्यशेषतः। त्यक्तुं कर्माण्यशेषतः। यस्तु कर्मफलत्यागी। यस्तु कर्मफलत्यागी। सत्यागीत्यभिधीयते। सत्यागीत्यभिधीयते। न हि देहभृता शक्यं त्यक्तुं कर्तुं कर्माण्यशेषतः। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः। यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः। यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः। यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। अनिष्टमिष्टं मिश्रं च। अनिष्टमिष्टं मिश्रं च। त्रिविधं कर्मणः फलम्। त्रिविधं कर्मणः फलम्। भवत्यत्यागिनां प्रेत्या। भवत्यत्यागिनां प्रेत्या। न तु सन्न्यासिनां क्वचित्। न तु सन्न्यासिनां क्वचित्। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलम्। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलम्। भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलम्। भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलम्। भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो। पञ्चैतानि महाबाहो। कारणानि निबोध मे। कारणानि निबोध मे। साङ्ख्ये कृतान्ते प्रोक्तानि। साङ्ख्ये कृतान्ते प्रोक्तानि। सिद्धये सर्वकर्मणाम्। सिद्धये सर्वकर्मणाम्। पञ्चैतानि महाबाहो कारणानि निबोध मे। पञ्चैतानि महाबाहो कारणानि निबोध मे। साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। पञ्चैतानि महाबाहो कारणानि निबोध मे। साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। पञ्चैतानि महाबाहो कारणानि निबोध मे। साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता। अधिष्ठानं तथा कर्ता। करणं च पृथग्विधम्। करणं च पृथग्विधम्। विविधाश्च पृथक् चेष्टा। विविधाश्च पृथक् चेष्टा। दैवं चैवात्र पञ्चमम्। दैवं चैवात्र पञ्चमम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधम्। विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम्। विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधम्। विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधम्। विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम्। शरीरवाङ्मनोभिर्यत्। शरीरवाङ्मनोभिर्यत्। कर्म प्रारभते नरः। कर्म प्रारभते नरः। न्याय्यं वा विपरीतं वा। न्यायं वा विपरीतं वा। पञ्चैते तस्य हेतवः। पञ्चैते तस्य हेतवः। शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः। शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः। न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः। न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः। न्याय्यं वा विपरीतं वा पञ्चैते तस्य हेतवः। शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः। न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सति कर्तारम्। तत्रैवं सति कर्तारम्। आत्मानं केवलं तु यः। आत्मानं केवलं तु यः। पश्यत्य कृतबुद्धित्वात्। पश्यत्य कृतबुद्धित्वात्। न स पश्यति दुर्मतिः। न स पश्यति दुर्मतिः। तत्रैवं सति कर्तारमात्मानं केवलं तु यः। तत्रैवं सति कर्तारमात्मानं केवलं तु यः। पश्यत्य कृतबुद्धित्वान् न स पश्यति दुर्मतिः। पश्यत्य कृतबुद्धित्वान् न स पश्यति दुर्मतिः। तत्रैवं सति कर्तारमात्मानं केवलं तु यः। पश्यत्य कृतबुद्धित्वान् न स पश्यति दुर्मतिः। तत्रैवं सति कर्तारमात्मानं केवलं तु यः। पश्यत्य कृतबुद्धित्वान् न स पश्यति दुर्मतिः। यस्य नाहङ्कृतो भावो। यस्य नाहङ्कृतो भावो। बुद्धिर्यस्य न लिप्यते। बुद्धिर्यस्य न लिप्यते। हत्वापि स इमान् लोकान्। हत्वापि स इमान् लोकान्। न हन्ति न निबध्यते। न हन्ति न निबध्यते। यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते। यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते। हत्वापि स इमान् लोकान् न हन्ति न निबध्यते। हत्वापि स इमान् लोकान् न हन्ति न निबध्यते। यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते। हत्वापि स इमान् लोकान् न हन्ति न निबध्यते। यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते। हत्वापि स इमान् लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता। ज्ञानं ज्ञेयं परिज्ञाता। त्रिविधा कर्म चोदना। त्रिविधा कर्म चोदना। करणं कर्म कर्तेति। करणं कर्म कर्तेति। त्रिविधः कर्म संग्रहः। त्रिविधः कर्म संग्रहः। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना। करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः। करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना। करणं कर्म कर्तेति त्रिविधः कर्म सङ्ग्रहः। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना। करणं कर्म कर्तेति त्रिविधः कर्म सङ्ग्रहः। हरि ज्ञानं कर्म च कर्ता च। ज्ञानं कर्म च कर्ता च। त्रिधैव गुणभेदतः। त्रिधैव गुणभेदतः। प्रोच्यते गुणसङ्ख्याने। प्रोच्यते गुणसङ्ख्याने। यथावच्छृणुतान्यपि। यथावच्छृणुतान्यपि। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः। प्रोच्यते गुणसङ्ख्याने यथावच्छृणुतान्यपि। प्रोच्यते गुणसङ्ख्याने यथावच्छृणुतान्यपि। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः। प्रोच्यते गुणसङ्ख्याने यथावच्छृणुतान्यपि। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः। प्रोच्यते गुणसङ्ख्याने यथावच्छृणुतान्यपि। सर्वभूतेषु येनैकम्। सर्वभूतेषु येनैकम्। भावमव्ययमीक्षते। भावमव्ययमीक्षते। अविभक्तं विभक्तेषु। अविभक्तं विभक्तेषु। तज्ज्ञानं विद्धि सात्विकम्। तज्ज्ञानं विद्धि सात्विकम्। सर्वभूतेषु येनैकं भावमव्ययमीक्षते। सर्वभूतेषु येनैकं भावमव्ययमीक्षते। अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। सर्वभूतेषु येनैकं भावमव्ययमीक्षते। अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। सर्वभूतेषु येनैकं भावमव्ययमीक्षते। अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। पृथक्त्वेन तु यज्ञानम्। पृथक्त्वेन तु यज्ञानम्। नानाभावान् पृथग्विधान्। नानाभावान् पृथग्विधान्। वेत्ति सर्वेषु भूतेषु। वेत्ति सर्वेषु भूतेषु। तज्ज्ञानं विद्धि राजसम्। तज्ज्ञानं विद्धि राजसम्। पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान्। पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान्। वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान्। वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान्। वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम्। यत्तु कृत्स्नवदेकस्मिन्। यत्तु कृत्स्नवदेकस्मिन्। कार्ये सक्तमहैतुकम्। कार्ये सक्तमहैतुकम्। अतत्त्वार्थवदल्पञ्च। अतत्त्वार्थवदल्पञ्च। तत्तामसमुदाहृतम्। तत्तामसमुदाहृतम्। यत् यत्तु कृत्स्नवदेकस्मिन् कार्ये सक्तमहैतुकम्। यत्तु कृत्स्नवदैकस्मिन् कार्ये सक्तमहैतुकम्। अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम्। अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम्। यत्तु कृत्स्नवदेकस्मिन् कार्ये सक्तमहैतुकम्। अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम्। यत्तु कृत्स्नवदेकस्मिन् कार्ये सक्तमहैतुकम्। अतत्त्वार्थवदल्पं च तत्तामसमुदाहृतम्। नियतं सङ्गरहितम्। नियतं सङ्गरहितम्। अरागद्वेषतः कृतम्। अरागद्वेषतः कृतम्। अफलप्रेप्सुना कर्म। अफलप्रेप्सुना कर्म। यत्तत् सात्विकमुच्यते। यत्तत् सात्विकमुच्यते। नियतं सङ्गरहितमरागद्वेषतः कृतम्। नियतं सङ्गरहितमरागद्वेषतः कृतम्। अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते। अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते। नियतं सङ्गरहितमरागद्वेषतः कृतम्। अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते। नियतं सङ्गरहितमरागद्वेषतः कृतम्। अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते। यत्तु कामेप्सुना कर्म। यत्तु कामेप्सुना कर्म। साहङ्कारेण वा पुनः। साहङ्कारेण वा पुनः। क्रियते बहुलायासम्। क्रियते बहुलायासम्। तद्राजसमुदाहृतम्। तद्राजसमुदाहृतम्। यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः। यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः। क्रियते बहुलायासं तद्राजसमुदाहृतम्। क्रियते बहुलायासं तद्राजसमुदाहृतम्। यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः। क्रियते बहुलायासं तद्राजसमुदाहृतम्। यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः। क्रियते बहुलायासं तद्राजसमुदाहृतम्। अनुबन्धं क्षयं हिंसाम्। अनुबन्धं क्षयं हिंसाम्। अनवेक्ष्य च पौरुषम्। अनवेक्ष्य च पौरुषम्। मोहादारभ्यते कर्म। मोहादारभ्यते कर्म। यत्तत्तामसमुच्यते। यत्तत्तामसमुच्यते। अनुबन्धं क्षयं हिंसामनवेक्ष्य च पौरुषम्। अनुबन्धं क्षयं हिंसामनवेक्ष्य च पौरुषम्। मोहादारभ्यते कर्म यत्तत्तामसमुच्यते। मोहादारभ्यते कर्म यत्तत्तामसमुच्यते। अनुबन्धं क्षयं हिंसामनवेक्ष्य च पौरुषम्। मोहादारभ्यते कर्म यत्तत्तामसमुच्यते। अनुबन्धं क्षयं हिंसामनवेक्ष्य च पौरुषम्। मोहादारभ्यते कर्म यत्तत्तामसमुच्यते। मुक्तसङ्गो नहं वादी। मुक्तसङ्गो नहं वादी। धृत्युत्साहसमन्वितः। धृत्युत्साहसमन्वितः। सिद्ध्यसिद्ध्योरुभयोरपि। सिद्ध्योर्निर्विकारः। सिद्ध्यसिद्ध्यो निर्विकारः। कर्ता सात्विक उच्यते। कर्ता सात्विक उच्यते। मुक्तसङ्गो नहंवादी धृत्युत्साहसमन्वितः। मुक्तसङ्गो नहंवादी धृत्युत्साहसमन्वितः। सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। मुक्तसङ्गो नहंवादी धृत्युत्साहसमन्वितः। सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते। मुक्तसङ्गो नहंवादी धृत्युत्साहसमन्वितः। सिद्ध्यसिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते। रागी कर्मफलप्रेप्सुः। रागी कर्मफलप्रेप्सुः। लुब्धो हिंसात्मको शुचिः। लुब्धो हिंसात्मको शुचिः। हर्षशोकान्वितः कर्ता। हर्षशोकान्वितः कर्ता। राजसः परिकीर्तितः। राजसः परिकीर्तितः। रागी कर्मफलप्रेप्सुर्लुब्धो हिंसात्मको शुचिः। रागी कर्मफलप्रेप्सुर्लुब्धो हिंसात्मको शुचिः। हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः। हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः। रागी कर्मफलप्रेप्सुर्लुब्धो हिंसात्मको शुचिः। हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः। रागी कर्मफलप्रेप्सुर्लुब्धो हिंसात्मको शुचिः। हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः। अयुक्तः प्राकृतस्तब्धः। अयुक्तः प्राकृतः स्तब्धः। शठो नैष्कृतिकोलसः। शठो नैष्कृतिकोलसः। विषादी दीर्घसूत्री च। विषादी दीर्घसूत्री च। कर्ता तामस उच्यते। कर्ता तामस उच्यते। अयुक्तः प्राकृतस्तब्धः शठो नैष्कृतिकोलसः। अयुक्तः प्राकृतस्तब्धः शठो नैष्कृतिकोलसः। विषादी दीर्घसूत्री च कर्ता तामस उच्यते। विषादी दीर्घसूत्री च कर्ता तामस उच्यते। अयुक्तः प्राकृतस्तब्धः शठो नैष्कृतिकोलसः। विषादी दीर्घसूत्री च कर्ता तामस उच्यते। अयुक्तः प्राकृतस्तब्धः शठो नैष्कृतिकोलसः। विषादी दीर्घसूत्री च कर्ता तामस उच्यते। बुद्धेर्भेदं धृतेश्चैव। बुद्धेर्भेदं धृतेश्चैव। गुणतस्त्रिविधं शृणु। गुणतस्त्रिविधं शृणु। प्रोच्यमानमशेषेण। प्रोच्यमानमशेषेण। पृथक्त्वेन धनञ्जय। पृथक्त्वेन धनञ्जय। बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु। बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु। प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय। प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय। बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु। प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय। बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु। प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय। प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी। यया धर्ममधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी यया धर्ममधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी यया धर्ममधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी यया धर्ममधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी। अधर्मं धर्ममिति या मन्यते तमसा वृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी अधर्मं धर्ममिति या मन्यते तमसा वृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी। अधर्मं धर्ममिति या मन्यते तमसा वृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी। अधर्मं धर्ममिति या मन्यते तमसा वृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी। धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः। क्रियाः। धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः। योगेनाप्यभिचारिण्या धृतिः सा पार्थ सात्विकी। योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी। धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः। योगेनाप्यभिचारिण्या धृतिः सा पार्थ सात्विकी। धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः। योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी। यया तु धर्मकामार्थान्। यया तु धर्मकामार्थान्। धृत्या धारयतेऽर्जुन। धृत्या धारयतेऽर्जुन। प्रसङ्गेन फलाकाङ्क्षी। प्रसङ्गेन फलाकाङ्क्षी। धृतिः सा पार्थ राजसी। धृतिः सा पार्थ राजसी। यया तु धर्मकामार्थान् धृत्या धारयतेऽर्जुन। यया तु धर्मकामार्थान् धृत्या धारयतेऽर्जुन। प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी। प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी। यया तु धर्मकामार्थान् धृत्या धारयतेऽर्जुन। प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी। यया तु धर्मकामार्थान् धृत्या धारयतेऽर्जुन। प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी। यया स्वप्नं भयं शोकम्। यया स्वप्नं भयं शोकम्। विषादं मदमेव च। विषादं मदमेव च। न विमुञ्चति दुर्मेधा। न विमुञ्चति दुर्मेधा। धृतिः सा पार्थ तामसी। धृतिः सा पार्थ तामसी। यया स्वप्नं भयं शोकं विषादं मदमेव च। यया स्वप्नं भयं शोकं विषादं मदमेव च। न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी। न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी। यया स्वप्नं भयं शोकं विषादं मदमेव च। न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी। यया स्वप्नं भयं शोकं विषादं मदमेव च। न विमुञ्चति दुर्मेधा धृतिः सा पार्थ तामसी। सुखं त्विदानीं त्रिविधम्। सुखं त्विदानीं त्रिविधम्। शृणु मे भरतर्षभ। शृणु मे भरतर्षभ। अभ्यासाद्रमते यत्र। अभ्यासाद्रमते यत्र। दुःखान्तं च निगच्छति। दुःखान्तं च निगच्छति। सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ। सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ। अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति। अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति। सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ। अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति। सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ। अभ्यासाद्रमते यत्र दुःखान्तं च निगच्छति। यत्र यत्तदग्रे विषमिव। यत्तदग्रे विषमिव। परिणामे मृतोपमम्। परिणामे मृतोपमम्। तत्सुखं सात्विकं प्रोक्तम्। तत्सुखं सात्विकं प्रोक्तम्। आत्मबुद्धिप्रसादजम्। आत्मबुद्धिप्रसादजम्। यत्तदग्रे विषमिव परिणामे मृतोपमम्। यत्तदग्रे विषमिव परिणामे मृतोपमम्। सत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसादजम्। सत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसादजम्। यत्तदग्रे विषमिव परिणामे मृतोपमम्। तत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसादजम्। यत्तदग्रे विषमिव परिणामे मृतोपमम्। तत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसादजम्। विषयेन्द्रियसंयोगात्। विषयेन्द्रियसंयोगात्। यत्तदग्रे मृतोपमम्। यत्तदग्रे मृतोपमम्। परिणामे विषमिव। परिणामे विषमिव। तत्सुखं राजसं स्मृतम्। तत्सुखं राजसं स्मृतम्। विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम्। विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम्। परिणामे विषमिव तत्सुखं राजसं स्मृतम्। परिणामे विषमिव तत्सुखं राजसं स्मृतम्। विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम्। परिणामे विषमिव तत्सुखं राजसं स्मृतम्। विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम्। परिणामे विषमिव तत्सुखं राजसं स्मृतम्। यदग्रे चानुबन्धे च। यदग्रे चानुबन्धे च। सुखं मोहनमात्मनः। सुखं मोहनमात्मनः। निद्रालस्य प्रमादोत्थम्। निद्रालस्य प्रमादोत्थम्। तत्तामसमुदाहृतम्। तत्तामसमुदाहृतम्। यदग्रे चानुबन्धे च सुखं मोहनमात्मनः। यदग्रे चानुबन्धे च सुखं मोहनमात्मनः। निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतम्। निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतम्। यदग्रे चानुबन्धे च सुखं मोहनमात्मनः। निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतम्। यदग्रे चानुबन्धे च सुखं मोहनमात्मनः। निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतम्। न तदस्ति पृथिव्यां वा। न तदस्ति पृथिव्यां वा। दिवि देवेषु वा पुनः। दिवि देवेषु वा पुनः। सत्त्वं प्रकृतिजैर्मुक्तम्। सत्त्वं प्रकृतिजैर्मुक्तम्। यदेभिः स्यात् त्रिभिर्गुणैः। यदेभिः स्यात् त्रिभिर्गुणैः। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः। सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः। सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः। सत्त्वं प्रकृतिजैर्मुक्तं तैं यदेभिः स्यात् त्रिभिर्गुणैः। न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तै यदेभिः स्यात् त्रिभिर्गुणैः। ब्राह्मणक्षत्रियविषाम् ब्राह्मणक्षत्रियविषाम् शूद्राणां च परन्तप शूद्राणां च परन्तप कर्माणि प्रविभक्तानि कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः स्वभावप्रभवैर्गुणैः। ब्राह्मणक्षत्रियविषां शूद्राणां च परन्तप ब्राह्मणक्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः। ब्राह्मणक्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः। ब्राह्मणक्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः। शमोदमस्तपः शौचम् शमोदमस्तपः शौचम् क्षान्तिरार्जवमेव च क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यम् ज्ञानं विज्ञानमास्तिक्यम् ब्रह्मकर्म स्वभावजम् ब्रह्मकर्म स्वभावजम्। शमोदमस्तपः शौचम् क्षान्तिरार्जवमेव च शमोदमस्तपः शौचम् क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यम् ब्रह्मकर्म स्वभावजम् ज्ञानं विज्ञानमास्तिक्यम् ब्रह्मकर्म स्वभावजम्। शमोदमस्तपः शौचम् क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यम् ब्रह्मकर्म स्वभावजम्। शमोदमस्तपः शौचम् क्षान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यम् ब्रह्मकर्म स्वभावजम्। शौर्यं तेजो धृतिर्दाक्ष्यम् शौर्यं तेजो धृतिर्दाक्ष्यम् युद्धे चाप्यपलायनम् युद्धे चाप्यपलायनम् दानमीश्वरभावश्च दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम् क्षात्रं कर्म स्वभावजम्। शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनम् शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनम् दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम् दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम्। शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनम् दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम्। शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनम् दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम्। कृषिगौरक्ष्यवाणिज्यम् कृषिगौरक्ष्यवाणिज्यम् वैश्यकर्म स्वभावजम् वैश्यकर्म स्वभावजम्। परिचर्यात्मकं कर्म परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् शूद्रस्यापि स्वभावजम्। कृषिगौरक्ष्यवाणिज्यम्। भक्ष्यवाणिज्यं वैश्यकर्म स्वभावजम्। कृषिगौरक्ष्यवाणिज्यं वैश्यकर्म स्वभावजम्। परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम्। परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम्। कृषिगौरक्ष्यवाणिज्यं वैश्यकर्म स्वभावजम्। परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम्। कृषिगौरक्ष्यवाणिज्यं वैश्यकर्म स्वभावजम्। परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम्। स्वे स्वे कर्मण्यभिरतः। स्वे स्वे कर्मण्यभिरतः। संसिद्धिर्लभते नरः। संसिद्धिर्लभते नरः। स्वकर्मनिरतः सिद्धिम्। स्वकर्मनिरतः सिद्धिम्। यथा विन्दति तच्छृणु। यथा विन्दति तच्छृणु। स्वे स्वे कर्मण्यभिरतः संसिद्धिर्लभते नरः। स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः। स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु। स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु। स्वे स्वे कर्मण्यभिरतः संसिद्धिर्लभते नरः। स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु। स्वे स्वे कर्मण्यभिरतः संसिद्धिर्लभते नरः। स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु। यतः प्रवृत्तिर्भूतानाम्। यतः प्रवृत्तिर्भूतानाम्। येन सर्वमिदं ततम्। येन सर्वमिदं ततम्। स्वकर्मणा तमभ्यर्च्य। स्वकर्मणा तमभ्यर्च्य। सिद्धिं विन्दति मानवः। सिद्धिं विन्दति मानवः। यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततम्। यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततम्। स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततम्। स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततम्। स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः। श्रेयान् स्वधर्मो विगुणः। श्रेयान् स्वधर्मो विगुणः। परधर्मात् स्वनुष्ठितात्। परधर्मात् स्वनुष्ठितात्। स्वभावनियतं कर्म। स्वभावनियतं कर्म। कुर्वन्नाप्नोति किल्बिषम्। कुर्वन्नाप्नोति किल्बिषम्। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात्। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात्। स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम्। स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम्। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात्। स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम्। श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात्। स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम्। सहजं कर्म कौन्तेय। सहजं कर्म कौन्तेय। सदोषमपि न त्यजेत्। सदोषमपि न त्यजेत्। सर्वारम्भा हि दोषेण। सर्वारम्भा हि दोषेण। धूमेनाग्निरिवावृताः। धूमेनाग्निरिवावृताः। सहजं कर्म कौन्तेय सदोषमपि न त्यजेत्। सहजं कर्म कौन्तेय सदोषमपि न त्यजेत्। सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः। सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः। सहजं कर्म कौन्तेय सदोषमपि न त्यजेत्। सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः। सहजं कर्म कौन्तेय सदोषमपि न त्यजेत्। सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः। असक्तबुद्धिः सर्वत्र। असक्तबुद्धिः सर्वत्र। जितात्मा विगतस्पृहः। जितात्मा विगतस्पृहः। नैष्कर्म्यसिद्धिं परमाम्। नैष्कर्म्यसिद्धिं परमाम्। सन्न्यासेनाधिगच्छति। सन्न्यासेनाधिगच्छति। असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः। असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः। नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति। नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति। असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः। नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति। असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः। नैष्कर्म्यसिद्धिं परमां सन्न्यासेनाधिगच्छति। सिद्धिं प्राप्तो यथा ब्रह्मा। सिद्धिं प्राप्तो यथा ब्रह्मा। तथाप्नोति निबोध मे। तथाप्नोति निबोध मे। समासेनैव कौन्तेय। समासेनैव कौन्तेय। निष्ठा ज्ञानस्य या परा। निष्ठा ज्ञानस्य या परा। सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे। सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे। समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा। समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा। सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे। समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा। सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे। समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा। बुद्ध्या विशुद्धया युक्तो। बुद्ध्या विशुद्धया युक्तो। धृत्यात्मानं नियम्य च। धृत्यात्मानं नियम्य च। शब्दादीन् विषयां त्यक्त्वा। शब्दादीन् विषयां त्यक्त्वा। रागद्वेषौ व्युद्धस्य च। रागद्वेषौ व्युद्धस्य च। बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं बुद्ध्यात्मानं नियम्य च। बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च। शब्दादीन् विषयां त्यक्त्वा रागद्वेषौ व्युदस्य च। शब्दादीन् विषयां त्यक्त्वा रागद्वेषौ व्युदस्य च। बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च। शब्दादीन् विषयां त्यक्त्वा रागद्वेषौ व्युदस्य च। बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च। शब्दादीन् विषयां त्यक्त्वा रागद्वेषौ व्युदस्य च। विविक्तसेवी लघ्वाशी। विविक्तसेवी लघ्वाशी। यत वाक्कायमानसः। यत वाक्कायमानसः। ध्यानयोगपरो नित्यम्। ध्यानयोगपरो नित्यम्। वैराग्यं समुपाश्रितः। वैराग्यं समुपाश्रितः। विविक्तसेवी लघ्वाशी यत वाक्कायमानसः। विविक्तसेवी लघ्वाशी यत वाक्कायमानसः। ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः। ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः। विविक्तसेवी लघ्वाशी यत वाक्कायमानसः। ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः। विविक्तसेवी लघ्वाशी यत वाक्कायमानसः। ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः। अहंकारं बलं दर्पम्। अहंकारं बलं दर्पम्। कामं क्रोधं परिग्रहम्। कामं क्रोधं परिग्रहम्। विमुच्य निर्ममः शान्तो। विमुच्य निर्ममः शान्तो। ब्रह्मभूयाय कल्पते। ब्रह्मभूयाय कल्पते। अहंकारं बलं दर्पं कामं क्रोधं परिग्रहम्। अहंकारं बलं दर्पं कामं क्रोधं परिग्रहम्। विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते। विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते। अहंकारं बलं दर्पं कामं क्रोधं परिग्रहम्। विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते। अहंकारं बलं दर्पं कामं क्रोधं परिग्रहम्। विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते। ब्रह्मभूतः प्रसन्नात्मा। ब्रह्मभूतः प्रसन्नात्मा। न शोचति न काङ्क्षति। न शोचति न काङ्क्षति। समः सर्वेषु भूतेषु। समः सर्वेषु भूतेषु। मद्भक्तिर्लभते पराम्। मद्भक्तिर्लभते पराम्। ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति। ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति। समः सर्वेषु भूतेषु मद्भक्तिर्लभते पराम्। समः सर्वेषु भूतेषु मद्भक्तिर्लभते पराम्। ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति। समः सर्वेषु भूतेषु मद्भक्तिर्लभते पराम्। ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति। समः सर्वेषु भूतेषु मद्भक्तिर्लभते पराम्। भक्त्या मामभिजानाति। भक्त्या मामभिजानाति। यावान्यश्चास्मि तत्त्वतः। यावान्यश्चास्मि तत्त्वतः। ततो मां तत्त्वतो ज्ञात्वा। ततो मां तत्त्वतो ज्ञात्वा। विशते तदनन्तरम्। विशते तदनन्तरम्। भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः। भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः। ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम्। ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम्। भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः। ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम्। भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः। ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम्। सर्वकर्माण्यपि सदा। सर्वकर्माण्यपि सदा। कुर्वाणो मद्व्यपाश्रयः। कुर्वाणो मद्व्यपाश्रयः। मत्प्रसादादवाप्नोति। मत्प्रसादादवाप्नोति। शाश्वतं पदमव्ययम्। शाश्वतं पदमव्ययम्। सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः। सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः। मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम्। मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम्। सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः। मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम्। सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः। मत्प्रसादादवाप्नोति शाश्वतं पदमव्ययम्। चेतसा सर्वकर्माणि। चेतसा सर्वकर्माणि। मयि सन्न्यस्य मत्परः। मयि सन्न्यस्य मत्परः। बुद्धियोगमुपाश्रित्य। बुद्धियोगमुपाश्रित्य। मच्चित्तः सततं भव। मच्चित्तः सततं भव। चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः। चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः। बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव। बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव। चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः। बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव। चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः। बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव। मच्चित्तः सर्वदुर्गाणि। मच्चित्तः सर्वदुर्गाणि। मत्प्रसादात् तरिष्यसि। मत्प्रसादात् तरिष्यसि। अथ चेत्त्वमहङ्कारात्। अथ चेत्त्वमहङ्कारात्। न श्रोष्यसि विनङ्क्ष्यसि। न श्रोष्यसि विनङ्क्ष्यसि। मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि। मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि। अथ चेत्त्वमहङ्कारान् न श्रोष्यसि विनंक्ष्यसि। अथ चेत्त्वमहङ्कारान् न श्रोष्यसि विनंक्ष्यसि। मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि। अथ चेत्त्वमहङ्कारान् न श्रोष्यसि विनंक्ष्यसि। मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि। अथ चेत्त्वमहङ्कारान् न श्रोष्यसि विनंक्ष्यसि। यदहङ्कारमाश्रित्य यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे न योत्स्य इति मन्यसे। मिथ्यैष व्यवसायस्ते मिथ्यैष व्यवसायस्ते प्रकृतिं त्वां नियोक्ष्यसि प्रकृतिं त्वां नियोक्ष्यति। रिपीट्। प्रकृतिस्त्वां नियोक्ष्यति प्रकृतिस्त्वां नियोक्ष्यति। यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे। मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति। यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति। यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति। स्वभावजेन कौन्तेय स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् करिष्यस्य वशोऽपि तत्। स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत्। स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत्। स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत्। ईश्वर सर्वभूतानां ईश्वर सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति हृद्देशेऽर्जुन तिष्ठति। भ्रामयन् सर्वभूतानि भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया यन्त्रारूढानि मायया। ईश्वर सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति ईश्वर सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति। भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया। ईश्वर सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया। ईश्वर सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति। भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया। तमेव शरणं गच्छ। तमेव शरणं गच्छ। सर्वभावेन भारत। सर्वभावेन भारत। तत्प्रसादात् परां शान्तिम्। तत्प्रसादात् परां शान्तिम्। स्थानं प्राप्स्यसि शाश्वतम्। स्थानं प्राप्स्यसि शाश्वतम्। तमेव शरणं गच्छ सर्वभावेन भारत। तमेव शरणं गच्छ सर्वभावेन भारत। तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। तमेव शरणं गच्छ सर्वभावेन भारत। तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। तमेव शरणं गच्छ सर्वभावेन भारत। तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम्। इति ते ज्ञानमाख्यातम्। इति ते ज्ञानमाख्यातम्। गुह्याद् गुह्यतरं मया। गुह्याद् गुह्यतरं मया। विमृश्यैतदशेषेण। विमृश्यैतदशेषेण। यथेच्छसि तथा कुरु। यथेच्छसि तथा कुरु। इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया। इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया। विमृश्यैतदशेषेण यथेच्छसि तथा कुरु। विमृश्यैतदशेषेण यथेच्छसि तथा कुरु। इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया। विमृश्यैतदशेषेण यथेच्छसि तथा कुरु। इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया। विमृश्यैतदशेषेण यथेच्छसि तथा कुरु। सर्वगुह्यतमं भूयः। सर्वगुह्यतमं भूयः। शृणु मे परमं वचः। शृणु मे परमं वचः। इष्टोऽसि मे दृढमिति। इष्टोऽसि मे दृढमिति। ततो वक्ष्यामि ते हितम्। ततो वक्ष्यामि ते हितम्। सर्वगुह्यतमं भूयः शृणु मे परमं वचः। सर्वगुह्यतमं भूयः शृणु मे परमं वचः। इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम्। इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम्। सर्वगुह्यतमं भूयः शृणु मे परमं वचः। इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम्। सर्वगुह्यतमं भूयः शृणु मे परमं वचः। इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितम्। मन्मना भव मद्भक्तो। मन्मना भव मद्भक्तो। मद्याजी मां नमस्कुरु। मद्याजी मां नमस्कुरु। मामे वैष्यसि सत्यन्ते। मामे वैष्यसि सत्यन्ते। प्रतिजाने प्रियोऽसि मे। प्रतिजाने प्रियोऽसि मे। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामे वैष्यसि सत्यन्ते प्रतिजाने प्रियोऽसि मे। मामे वैष्यसि सत्यन्ते प्रतिजाने प्रियोऽसि मे। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामे वैष्यसि सत्यन्ते प्रतिजाने प्रियोऽसि मे। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामे वैष्यसि सत्यन्ते प्रतिजाने प्रियोऽसि मे। सर्वधर्मान् परित्यज्य सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज मामेकं शरणं व्रज। अहं त्वा सर्वपापेभ्यो अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः मोक्षयिष्यामि मा शुचः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज। अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज। अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज। अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। इदं ते नातपस्काय इदं ते नातपस्काय नाभक्ताय कदाचन नाभक्ताय कदाचन। न चाशुश्रूषवे वाच्यम् न चाशुश्रूषवे वाच्यम् न च मायोऽभ्यसूयति न च मायोऽभ्यसूयति। इदं ते नातपस्काय नाभक्ताय कदाचन इदं ते नातपस्काय नाभक्ताय कदाचन। न चाशुश्रूषवे वाच्यं न च मायोऽभ्यसूयति न चाशुश्रूषवे वाच्यं न च मायोऽभ्यसूयति। इदं ते नातपस्काय नाभक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मायोऽभ्यसूयति। इदं ते नातपस्काय नाभक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मायोऽभ्यसूयति। य इमं परमं गुह्यम् य इमं परमं गुह्यम् मद्भक्तेष्वभिधास्यति मद्भक्तेष्वभिधास्यति। भक्तिं मयि परां कृत्वा भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः मामे वैष्यत्य संशयः। य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति। भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः। य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः। य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैष्यत्य संशयः। न च तस्मान् मनुष्येषु न च तस्मान्मनुष्येषु कश्चिन्मे प्रियकृत्तमः। कश्चिन्मे प्रियकृत्तमः। भविता न च मे तस्मात्। भविता न च मे तस्मात्। अन्यः प्रियतरो भुवि। अन्यः प्रियतरो भुवि। न च तस्मात् मनुष्येषु कश्चिन्मे प्रियकृत्तमः। न च तस्मान्मनुष्येषु कश्चिन्मे प्रियकृत्तमः। भविता न च मे तस्मादन्यः प्रियतरो भुवि। भविता न च मे तस्मादन्यः प्रियतरो भुवि। न च तस्मात् मनुष्येषु कश्चिन्मे प्रियकृत्तमः। भविता न च मे तस्मादन्यः प्रियतरो भुवि। न च तस्मान्मनुष्येषु कश्चिन्मे प्रियकृत्तमः। भविता न च मे तस्मादन्यः प्रियतरो भुवि। अध्येष्यते च य इमम्। अध्येष्यते च य इमम्। धर्म्यं संवादमावयोः। धर्म्यं संवादमावयोः। ज्ञानयज्ञेन तेनाहम्। ज्ञानयज्ञेन तेनाहम्। इष्टस्यामिति मे मतिः। इष्टस्यामिति मे मतिः। अध्येष्यते च य इमं धर्म्यं संवादमावयोः। अध्येष्यते च य इमं धर्म्यं संवादमावयोः। ज्ञानयज्ञेन तेनाहमिष्टस्यामिति मे मतिः। ज्ञानयज्ञेन तेनाहमिष्टस्यामिति मे मतिः। अध्येष्यते च य इमं धर्म्यं संवादमावयोः। ज्ञानयज्ञेन तेनाहमिष्टस्यामिति मे मतिः। अध्येष्यते च य इमं धर्म्यं संवादमावयोः। ज्ञानयज्ञेन तेनाहमिष्टस्यामिति मे मतिः। श्रद्धावाननसूयश्च। श्रद्धावाननसूयश्च। शृणुयादपि यो नरः। शृणुयादपि यो नरः। सोऽपि मुक्तः शुभाल्लोकान्। सोऽपि मुक्तः शुभाल्लोकान्। प्राप्नुयात् पुण्यकर्मणाम्। प्राप्नुयात् पुण्यकर्मणाम्। श्रद्धावाननसूयश्च शृणुयादपि यो नरः। श्रद्धावाननसूयश्च शृणुयादपि यो नरः। सोऽपि मुक्तः शुभाल्लोकान् प्राप्नुयात् पुण्यकर्मणाम्। सोऽपि मुक्तः शुभाल्लोकान् प्राप्नुयात् पुण्यकर्मणाम्। श्रद्धावाननसूयश्च शृणुयादपि यो नरः। सोऽपि मुक्तः शुभाल्लोकान् प्राप्नुयात् पुण्यकर्मणाम्। श्रद्धावाननसूयश्च शृणुयादपि यो नरः। सोऽपि मुक्तः शुभाल्लोकान् प्राप्नुयात् पुण्यकर्मणाम्। कच्चिदेतच्छ्रुतं पार्थ। कच्चिदेतच्छ्रुतं पार्थ। त्वयैकाग्रेण चेतसा। त्वयैकाग्रेण चेतसा। कच्चिदज्ञानसम्मोहः। कच्चिदज्ञानसम्मोहः। प्रनष्टस्ते धनञ्जय। प्रनष्टस्ते धनञ्जय। कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा। कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा। कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय। कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय। कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय। कच्चिदेतच्छ्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय। अर्जुन उवाच। अर्जुन उवाच। नष्टो मोहस्मृतिर्लब्धा। नष्टो मोहस्मृतिर्लब्धा। त्वत्प्रसादान्मयाच्युत। त्वत्प्रसादान्मयाच्युत। स्थितोऽस्मि गतसन्देहः। स्थितोऽस्मि गतसन्देहः। करिष्ये वचनं तव। करिष्ये वचनं तव। नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत। नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत। स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत। स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत। स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव। सञ्जय उवाच। सञ्जय उवाच। इत्यहं वासुदेवस्य। इत्यहं वासुदेवस्य। पार्थस्य च महात्मनः। पार्थस्य च महात्मनः। संवादमिममश्रौषम्। संवादमिममश्रौषम्। अद्भुतं रोमहर्षणम्। अद्भुतं रोमहर्षणम्। इत्यहं वासुदेवस्य पार्थस्य च महात्मनः। इत्यहं वासुदेवस्य पार्थस्य च महात्मनः। संवादमिममश्रौषमद्भुतं रोमहर्षणम्। संवादमिममश्रौषमद्भुतं रोमहर्षणम्। इत्यहं वासुदेवस्य पार्थस्य च महात्मनः। संवादमिममश्रौषमद्भुतं रोमहर्षणम्। इत्यहं वासुदेवस्य पार्थस्य च महात्मनः। संवादमिममश्रौषमद्भुतं रोमहर्षणम्। व्यासप्रसादाच्छ्रुतवान्। व्यासप्रसादाच्छ्रुतवान्। एतद्गुह्यमहं परम्। एतद्गुह्यमहं परम्। योगं योगेश्वरात् कृष्णात्। योगं योगेश्वरात् कृष्णात्। साक्षात् कथयत स्वयम्। साक्षात् कथयत स्वयम्। व्यासप्रसादाच्छ्रुतवानेतद्गुह्यमहं परम्। व्यासप्रसादाच्छ्रुतवानेतद्गुह्यमहं परम्। योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयम्। योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयम्। व्यासप्रसादाच्छ्रुतवानेतद्गुह्यमहं परम्। योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयम्। व्यासप्रसादाच्छ्रुतवानेतद्गुह्यमहं परम्। योगं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयम्। राजन् संस्मृत्य संस्मृत्य। राजन् संस्मृत्य संस्मृत्य। संवादमिममद्भुतम्। संवादमिममद्भुतम्। केशवार्जुनयोः पुण्यम्। केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः हृष्यामि च मुहुर्मुहुः। राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम् राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः। राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः। राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः। तच्च संस्मृत्य संस्मृत्य तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतम् हरेः रूपमत्यद्भुतम् हरेः। विस्मयो मे महान् राजन् विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः हृष्यामि च पुनः पुनः। तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतम् हरेः तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतम् हरेः। विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः। तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतम् हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः। तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतम् हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः। यत्र योगेश्वरः कृष्णो यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः तत्र श्रीर्विजयो भूतिः। ध्रुवा नीतिर्मतिर्मम ध्रुवा नीतिर्मतिर्मम। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः।